कमालिकं विदधते पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां मंत्र कराग्रे वसते लक्ष्मी सरस्वती सरस्वती केतु गोविंद प्रभाते करदर्शनम् समुद्र वसने देवी पर्वतमण्डले पत्नी नमस्तुभ्यं पादस्थ क्षमस्व मे ब्रह्मा मुरारी श्रीमुरान्तकारी भानो शशिको विसुतो गुणच्च अस्माकं देश प्राणेभ्योऽपि प्रियतर अस्ति। अस्य समृद्धो विविध संस्कृतो च वयं गौरवम् अनुभावं वयमस्य सुयोग्या अधिकारिणी भवितुं प्रयत्माना भविष्यामः। वयं स्वपित्रो शिक्षकाणां गुरूणां च सदैव सम्मानं करिष्यामः। सर्वे सह शिष्टतया व्यवहारं करि जनजीवनं च प्रभावितं। शिक्षाक्षेत्रे नवीनशैक्षणिक सत्रस्य आरम्भः जातः। विद्यालयेषु विद्यार्थिनाम् उत्साहपूर्वकं स्वागतं क्रियते। पर्यावरण संरक्षणाय देश वृक्षारोपण कार्यक्रमाः आयोजन्ते। नागरिक रचितवान् उत्तर वाल्मीकिः। पृथ्व्यां नदी एकं रत्नमिव अस्ति। एषा सर्वेभ्यः जीवेभ्यः जलं दत्त्वा जीवनं प्रददाति। जलं विना जीवनम् असम्भवम्। संस्कृते जलस्य